ఛానల్ ప్రేక్షక మహాశైలకు స్వాగతం శ్రీ దక్షిణామూర్తి అష్టోత్తర శతనామావళి ఓం విద్య రూపిణే నమ్మ ఓ మహాయోగి ఓం శుద్ధ జ్ఞానినే నమ పినాకృతే నమ్మ सर्वाङ्गिने नमः ॐ रत्नमौलये नमः ॐ जटाधराय नमः ॐ गङ्गाधराय नमः ॐ अचलवासिने नमः ॐ महाज्ञानिने नमः ॐ समाधिकृते नमः ॐ अप्रमेयाय नमः ॐ योगनिधये नमः ॐ तारकाय नमः ॐ भक्तवत्सलाय नमः ब्रह्मरूपिणे नमः ॐ जगद्व्यापिने नमः ॐ विष्णुमूर्तये नमः ॐ पुरातनाय नमः ॐ उक्षुवाहाय नमः ॐ चर्मवाससे नमः पीताम्बरविभूषणाय नमः ॐ मोक्षदायिने नमः ॐ मोक्षनिधये नमः ॐ अन्धकारये नमः ॐ जगत्पतये नमः ॐ विद्याधारिणे नमः विद्याधारिणे नमः ॐ शुक्लतनवे नमः ॐ विद्यादायिने नमः ॐ गणाधिपाय नमः ॐ प्रौढापस्मृतिसंहात्रे नमः ॐ शशिमौळये नमः ॐ महास्वनाय नमः ॐ सामप्रियाय नमः ॐ अव्ययाय नमः ॐ साधवे नमः ॐ सर्ववेदैरलङ्कृताय नमः ॐ हस्ते वह्निदराय नमः ॐ श्रीमते मृगधारिणे नमः ॐ वशङ्कराय नमः ॐ यज्ञनाथाय नमः ॐ क्रतुध्वंसिने नमः ॐ यज्ञभोक्त्रे नमः ॐ यमान्तकाय नमः ॐ भक्तानुग्रहमूर्तये नमः ॐ भक्तसेव्याय नमः ॐ वृषध्वजाय नमः भस्मो सर्वांगाय नमः ॐ अक्षमालाधराय नमः ॐ महते नमः ॐ त्रैमूर्तये नमः ॐ परब्रह्मणे नमः ॐ नागराजैरलङ्कृताय नमः ॐ शान्तरूपाय महाज्ञानिने नमः ॐ सर्वलोकविभूषणाय नमः ॐ अर्धनारीश्वराय नमः ॐ देवाय नमः ॐ मुनिसेव्याय नमः ॐ सुरोत्तमाय नमः ॐ व्याख्यानदेवाय नमः ॐ भगवते नमः ॐ रविचन्द्राग्निलोचनाय नमः जगद्गुरवे नमः ॐ महादेवाय नमः ॐ महानन्दपरायणाय नमः ॐ जटाधारिणे नमः ॐ महायोगिने नमः ज्ञानमालैरलङ्कृताय नमः ॐ व्योमगङ्गाजलस्थानाय नमः ॐ विशुद्धाय नमः ॐ यतये नमः ॐ ॐताय नमः ूर्तये नमः ॐ महायोगिने नमः ॐ महासारस्वतप्रदाय नमः ॐ व्योममूर्तये नमः ॐ भक्तानमिष्टाय नमः ॐ कामफलप्रदाय नमः ॐ परमूर्तये नमः ॐ चित्ररूपिणे नमः ॐ तेजोमूर्तये नमः ॐ अनामयाय नमः वेदवेदाङ्गतत्त्वज्ञाय नमः ॐ चतुष्षष्टिकलानिधये नमः ॐ भवरोगभयध्वंसिने नमः ॐ भक्तानभयप्रदाय नमः ॐ नीलग्रीवाय नमः ॐ ललाटाक्षाय नमः ॐ गजचर्मणे नमः ॐ गतिप्रदाय नमः ॐ आरागिणे नमः ॐ कामदाय नमः ॐ तपस्विने नमः ॐ विष्णुवल्लभाय नमः ॐ ब्रह्मचारिणे नमः ॐ सन्यासिने नमः गृहस्थाश्रमकारणाय नमः ॐ दान्ताय नमः ॐ शमवतां श्रेष्ठाय नमः ॐ सत्यरूपाय नमः ॐ दयापराय नमः योगपट्टाभिरामाय नमः ॐ वीणाधारिणे नमः ॐ विचेतनाय नमः ॐ मतिप्रज्ञासुधाधारिणे नमः मुद्रापुस्तकधारणाय नमः ॐ वेतालादिपिशाचौघ राक्षसौघविनाशनाय नमः ॐ रोगाणां विनिहन्त्रे नमः ॐ सुरेश्वराय नमः इति श्री దక్షిణామూర్తి అష్టోత్తర శతనామావళి సంపూర్ణం ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా మాకు తెలియజేయండి అలాగే